लग्नं सुदिनं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं दैवबलं तदेव लक्ष्मीपते धिकृसुरामि श्रीलक्ष्मीनारायणाभ्ये नमः महेश्वराभ्ये नमः शशिपुरन्दराभ्ये नमः वाणीहिरण्यगर्भाभ्ये नमः सीतारामाभ्ये नमः सीतारामाभ्ये नमः माता पितृभ्यो नमः इष्टदेवता कुलदेवताभ्यो नमः सर्वेभ्यो देवेभ्यो नमो नमः शुभकस्य दन्तस्य कपिलो गजकर्णिकः लम्बोदरस्य विकटो विघ्ननाशो गणाधिपः धूम्रकेतुर्गणाध्यक्षो बालचन्द्रो गजाननः द्वादशैतानि नामानि यप्पटे जुनियादपि विद्यारम्भे वाहे च प्रवेशे निर्गमे तदा सङ्ग्रामे सङ्कटे चैव विघ्नतस्य न जायते सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तुते नेत्राचम्या ओम केशवाय नमः नारायणाय नमः माधवाय नमः गोविन्दाय नमः विष्णवे नमः मधुसूदनाय नमः त्रिपुरानारसिंहाय अच्युताय नमः जनार्दनाय नमः उपेन्द्राय नमः हरे नमः श्रीकृष्णाय नमः श्रीकृष्णपरब्रह्मणे नमः शुभाभ्यां शुभे शोभने मुहूर्ते अद्य ब्रह्मणा द्वितीय प्राणाब्दे श्वेतवराह कल्पे वयं सुस्ति श्री क्रोधिनाम दक्षिणायने हेमन्तमार्गशीर्षमासे कृष्णपक्षाध्यायिन्दो एकादष्टायां शोभातीतो यजमानस्याः तेलंगाणा राष्ट्र मुख्यमंत्रिवर्याः श्री येन्मल रेवती नामधेयस्य जननगोत्रोवस्य सर्वेषां सहकुटुम्बानां सपरिवाराणां सर्वे राष्ट्रजनानां कोडंगल भक्तजनानां क्षेमस्थैर्य विजय वीर्य भयायुरारोग्य ऐश्वर्याभिवृद्ध्यर्थं धर्मार्थकैष्टकामार्थं गुरुकुल भवन निर्माणत्वेन भूमि पूजागत महागणपतिदेवता पूजां च करिष्ये महागणाधिपतिदेवताभ्यो नमः ध्यायामि ध्यानं समर्पयामि ओम नमो व्रातपतये नमो गणपतये नमो प्रमदपतये नमस्ते लंबोदराय एकदंताय विघ्न विनाशिने शिवसुताय श्री वरदमूर्तये नमः श्री महागणपति देवताभ्यो नमः आयुध देवताभ्यो नमः अलंकारार्थे ओम गन्धद्वारांजनादर्शामित्यपुष्टाङ्करेशने ईश्वरीं सर्वभूतानां तामिहो अपफये श्रियं सर्वोपचारार्थे अक्षतानि समर्पयामि महागणपति देवताभ्यो नमः सर्वोपचारार्थे प्रार्थना नमस्कारान् समर्पयामि काफलनीर्याफला पुष्पायास्य पुष्पनेः बृहस्पतिसोदास्तारो पञ्चम दोगमासः ओम तच्छंयोरावरणीयमहे गातुं यज्ञाय गातुं यज्ञपतये देवी स्वस्तिरस्तुनः स्वस्तिर्मानुषेभ्यः ऊर्ध्वजगातु भेषजो शन्नो सुतिपदेः संचतुष्पदे सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तुते ओम तच्छंयोरावरणीयमहे गातुं यज्ञाय गातुं यज्ञपतये देवी स्वस्तिरस्तुनः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजो शन्नो सुतिपदेः शं चतुष्पदे ओम शान्ति शान्ति शान्तिः वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तपसस्तु पारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वानि अभिवदनिदास्ते धाता पुरस्ताचमुदा जहार शक्रपर विद्वान् प्रतिशस्त्रदस्रः तमेवं विद्वान् अमृतय भवति नान्यपन्थायनाय विद्यते यज्ञेन यज्ञमय सन्त देवाः तानि धर्मान् प्रथमान्यासन् ते हनाकं महिमारसचन्द्रे तत्र पूर्वे साध्या सन्ति देवाः अद्य सम्भूत प्रतिवैरसाः च विश्वकर्मणसमवर्तताधि तस्य त्वष्टा विदधद्रूपमेति तत्पुरुषस्य विश्वमाजानमग्रेः वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तपसस्परस्तात् तमेवं विद्वानमृतय भवति नान्यपन्था विदितेनाय प्रजापतिश्चरतिगर्भेऽन्तः अजायमानो बहुधा विजायते तस्य धीरः परिजानन्ति योनिम् मरीचीनां पदमिच्छन्ति वेदसः यो देवेभ्यो दमति यो देवानां पुरोहितः यो देवेभ्यो जातः नमो ऋचाय ब्राह्महे ऋचं ब्राह्मं जनयन्तः देवाग्रतब्रुवन् यस्मैवं ब्राह्मणो विद्यात् तस्य धीरा सन्वसेः ईशते लक्ष्मीशपत्न्योः अहोरात्रे
पार्श्वे नक्षत्राणि रूपम् अस्ति नोवाच्यम् इष्टं मनीषाणा अमं मनीषाणा सर्वं मनीषाणा सोना पृथिवी भवानुक्षरा निवेशने गच्छान शर्मस प्रदाः भूमिर्भूमिर्धेर्न देवरन्तरिस्थं महित्वा उपस्थे देवी मन्नादमन्नादायते आयङ्गो बृहसन्धातरं पुरः पितरं च प्रियं शवाः त्रिंशद्धामा वाक्पताय प्रस्तस्य महद्भिः अस्य प्राणन्तशरदिरोशना व्याख्यान्मयस्य वाः वेदिनी देवसुन्दरा शादुषदा देवी वासवीः ब्रह्मोच्चसेन्दे देवी हिरण्यगर्भणे देवी प्रसवरेः सत्ये सदायने सिदा भद्रं कर्णेः विसृण्याम देवाः भद्रं पश्ये माक्षिपरियत्राः श्रीरङ्गैः सुष्ठुभागं सस्तनोभिरे पशेम देवहितमिदायोः स्वस्ति न इन्द्रो वृत्रस्रवाः स्वस्ति न पूषा विश्ववेदाः स्वस्ति नस्तारिक्षरिष्ठनेमिः स्वस्ति नो बृहस्पतिर्दधातु भूमिपूजाङ्गत्वेन भूमिदेवताभ्ये नमः सर्वपुषारार्थे गन्धाक्षितपत्रपुष्पाञ्जलिं समर्पयामि निर्याफला पुष्पायास पुष्पिणेः बृहस्पतिसुतास्तानो पञ्चम भगुमासः बाबू राई दिशे ये राई दी बाबू राई दिशे बाबू भूमि देवता नमः सर्वपुषारार्थे गन्धाक्षितपत्रपुष्पाणि समर्पयामि ध्रुवन्ते राजावरुणो ध्रुवन् देवो बृहस्पतिः ध्रुवन्त इन्द्रशाग्निस्य राष्ट्रं धारयतां ध्रुवम् ध्रुवन्ते राजावरुणो ध्रुवन् देवो बृहस्पतिः ध्रुवन्त इन्द्रशाग्निस्य राष्ट्रं धारयतां ध्रुवम् ముగ్గురండి ఎవరు ఓం తత్సంయో రావణేమః గాతుం యజ్ఞాయ గాతుం యజ్ఞపతయే దేవీ స్వస్తిరస్నాః స్వస్తిర్మానుషేభ్యः ఊర్ధ్వం జిగాతు భేషజో సన్నాసుధిపదే శం చతుష్పదే भूमि पूजन मुहूर्त सुमुहूर्तस्तु आदित्याय सोमाय मंगलाय बुधाय च गुरु शुक्र शनिपश्य राहुवे केतवे नमः ध्रुवन्ते राजावरुणो ध्रुवन् देवो बृहस्पतिः ध्रुवन्त ध्रुवन्ते राजावरुणो ध्रुवन् देवो बृहस्पतिः ध्रुवन्त इन्द्रशाग्निस्य ध्रुवम् అవి పట్టుకునేరు డిపార్ట్మెంట్ లేరు రాండి ముందుకు బాబు ఇటు రామా ధ్రువంతే రాజావరుణో ధ్రువందేవో బృహస్పతిః ధ్రువంతేంద్రశాగ్నిస్య ధారయతాం ధ్రువం మధ్యలో రాక భూమిదేవతాభ్యో నమః మంచిగా కెమెరా దగ్గర ఉండి అప్పులు అందియండి మీరు కూడా చేయాలి అందరు కూలీ బాబు రండి ముందుకు రండి ముందర పంపుతారు బాబు ఇక్కడ
ఏంటి సార్ కాంట్రాక్ట్ అక్కడికి వెళ్ళి ఇక్కడికి వెళ్ళి సార్ ఇది సార్కి సార్ నాకు బాబు అందరికీ ముందు